श्रीकुलशेखराळ्वारु प्रसाद मुकुन्दमाल गुश्यते यस्य नगरे रङ्गयात्रादिने दिने तमहं शिरसा वन्दे राजानां कुलशेखरं श्रीवल्लभेति वरदेति दयापरेति भक्तप्रियेति भवलुण्ठनकोपिदेति नाधेति नागशयनेति जगन्निवासेति आलापिनं प्रतिपदं कुरु मां जयतु जयतु देवो देवकीनन्दनोऽयं जयतु जयतु, जयतु कृष्णो वृष्णिवंशप्रदीपः जयतु जयतु मेघश्यामलः कोमलाङ्गो जयतु जयतु भारनाशो मुकुन्दः मुकुन्दमूर्त्ना प्रणिपत्ययाचे भवन्तमेकान्तमियन्तमर्थम् अविस्मृतित्वच्चरणा रविन्दे भवे भवे मेस्तु भवत्प्रसादात् नाहं वन्दे तव चरणयो कुम्भीपाकं गुरुमपि हरे नारकं नापनेतुं रम्या रामा मृदुतनुलतानन्दनेनापिरन्तुं भावे भावे हृदयभवने भावयेयं भवन्तं नास्ता धर्मे न ना वसुनितयेनैव कामोपभोगे यद्यद्भव्यं भवतु भगवन् पूर्वकर्मानुरूपम् एतत्प्रार्थ्यं मम बहुमतं जन्मजन्मान्तरेऽपि त्वत्पादाम्बोरुहयुगगता निश्चला भक्तिरस्तु दिवि वा भुवि वा ममास्तु वासो नरके वा नरकान्तकः प्रकामम् अवधीरितशरदारविन्दौ चरणते मरणेऽपि चिन्तयानि कृष्णत्वदीयपदपङ्कजपञ्जरान्त अद्वैवमे विशतु मानसराजहंस प्राणप्रयाणसमयेकभवादपि तै कण्ठावरोधनविधौ स्मरणं कुतस्ते चिन्तयामि हरिमेव सन्ततं मन्द मन्दहसिताननाम्बुजं नन्दगोपतनयं परात्परं नारदादिमुनिवृन्दवन्दितं करचरणसरोजे कान्तिमन्नेत्रमीने श्रममुषिभुजवी व्याकुले बाधमार्गे हर्ष विरि सह्यााजोजलौम भवरुपरीघन्नखेदा सरसी जनयने सशंखचक्रे मुद्मा विरमस्वचितर सुखतरमपरम न जाने हरिचरणस्मरणतेन तुल्यम